श्रीभगवान् उवाच श्रीभगवान् उवाच उवाच अभयं सत्त्वसंशुद्धिः अभयं सत्त्वसंशुद्धिः सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः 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 दानन्दमश्च यज्ञश्च

मोक्षाय दैवी सम्पद्विमोक्षाय दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता निबन्धाय सुरीमता च सम्पदं दैवीं माषु सम्पदं दैवीं माषु च सम्पदं दैवीमभिजातोऽसि पाण्डव जातोऽस्त्री पाण्डव अभिजातोश्री पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् द्वौ भूतसर्गौ लोकेऽस्मिन् द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैव आसुर एव च दैव आसुर एव च दैव विस्तरशः प्रोक्तः प्रवृत्तिं च निवृत्तिं च प्रवृत्तिं च निवृत्तिं च प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः जनादुरासुराः जनादुरासुराः न शौचन्नापि चाचारो न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते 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 जगदाहुरनीश्वरम् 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 अपरस्परसम्भोतम्भो

आशा पाशश तैरबद्धाह। आशा पाशश तैरबद्धाह।

हम भोगी ईश्वरो हम भोगी ईश्वरो हम भोगी सिद्धो हम बलवान सुखी सिद्धो हम बलवान सुखी सिद्धो हम बलवान सुखी आध्यो भिजनवानस्मि आध्यो भिजनवानस्मि आध्यो भिजनवानस्मि कोन्योस्ति सदृशो मया कोन्योस्ति यक्षे दास्यामि मोदिष्ये यक्षे दास्यामि मोदिष्ये यक्षे दास्यामि मोदिष्ये इत्यज्ञान विमोहिताः इत्यज्ञान विमोहिताः इत्यज्ञान विमोहिताः अनेक चित्त विभ्रांता